वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निकमहाभाष्ये प्रत्याहाराह्निके णकारस्य द्विरनुबन्धकरणम् इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः नकारः द्विः अनुबन्धः क्रियते ऐवन् सूत्रे लन् सूत्रे च। तत्र अण् प्रत्याहारः इन् प्रत्याहारः पूर्वणकारेण वा परणकारेण वा इति संशयः। अयं पाठ्यांशस्य प्रथमः अंशः। द्वितीयः अंशः ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रे अण्पदं वर्तते, केणः इति सूत्रेपि अण्पदं वर्तते। तत्र पूर्वणकारेण प्रत्याहारः उत परणकारेणेति विचारः। तृतीयः अंशः अनोप्रगृह्यस्यानुनासिकः इति सूत्रम्। एवं तत्रापि अन्ग्रहणं वर्तते। तथा उरन् रपरः तत्रापि अन् प्रत्याहारः गृहीतः। तत्र संशयः भवति पूर्वणकारेण परणकारेण वा इति। तत्र सर्वत्र पूर्वणकारेण इति सिद्धान्तः कृतः। उरन् रपरः इत्यत्र एकदेशि तटस्थयोः मध्ये महान् विचारः प्रवृत्तः। पाठ्यांश विवरण संदर्भे तत्सर्वं पाठ्यते। ततः अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रम्। तत्र अन्ग्रहणं पूर्वणकारेण परणकारेण वा इति संशयः। तत्र समाधानं रुत् इति तपरकरणेन परणकारेण अत्र प्रत्याहारः इति सिद्धान्तः कृतः। तदनन्तरं इन् प्रत्याहारः पूर्वणकारेण उत परणकारेण वा इति। कुत्र अचिश्नुधातु भ्रुवां तत्र व्योः इति निर्देशः वर्तते। तत्रापि इन् इति कर्तुं शक्यते। इवोः इति निर्देशसामर्थ्यात् सर्वत्र इन् प्रत्याहारः परणकारेणैव इति सिद्धान्तः कृतः। अन्तिमः अंशः द्विवारं नकारानुबन्धकरणं किमर्थम् एवं रीत्या विचारः प्रवृत्तः। अन्ते व्याख्यानतो विशेष प्रतिपत्तिः न हि सन्देहादलक्षणम् इति तेन संशयनिवृत्तिः कृता। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः ऐवन् सूत्रे णकारः वर्तते, लन् सूत्रे च णकारः वर्तते। तत्र अन् प्रत्याहारः कर्तव्यः। एवमेव इन् प्रत्याहारः। तत्र संशयः जायते पूर्वणकारेण वा परणकारेण वा इति। प्रथमतः ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रम्। तत्र अन्ग्रहणं वर्तते पूर्वेण वा परेण वा इत्युक्तौ अन्ग्रहण सामर्थ्यात् तत्र पूर्वणकारेण इति सिद्धान्तः कृतः। ततः केनः तत्रापि अण् प्रत्याहारः वर्तते इत्युक्तौ तत्रापि अन्ग्रहण सामर्थ्यात् अथवा अचश्च अचः इति उपतिष्ठते इति समाधानम् उक्तम्। तदुत्तरम् अनोप्रगृह्यस्यानुनासिकः तत्रापि अन्ग्रहणं वर्तते। तत्र पूर्वणकारेण परणकारेण वा इति संशयः उत्थापितः। तत्र किमुक्तम् अचोप्रगृह्यस्यानुनासिकः इति वक्तुं शक्यते। तद्ग्रहणसामर्थ्यात् तत्रापि पूर्वणकारेणैव इति। तदुत्तरम् उरन् रपरः इति सूत्रं स्वीकृतम्। तत्र अण् ऋकारस्य स्थाने यः अण् सः रपरः सन्नेव प्रवर्तते। तत्र अण् प्रत्याहारः पूर्वणकारेण वा परणकारेण वा इत्युक्तौ उरन्
इत्यस्य स्थाने उरज्रपरः इति वक्तुं शक्यते अन्ग्रहणसामर्थ्यात् इति तत्रापि समाधानम् उक्तम्। तत्र एकदेशि तटस्थयोः मध्ये महान् विचारः उरन्ध्रपरः इति सूत्रव्याख्यानसन्दर्भे भाष्ये प्रवृत्तः। अनन्तरम् अणुदित्सवर्णस्य च प्रत्ययः तत्र अन्ग्रहणं पूर्वणकारेण वा परणकारेण वा इति पुनः संशयः। तत्र किमुक्तम् उर्ऋत् इति किल सूत्रं, तत्र ऋत् इति तपरकरणं कृतं, तपरकरण सामर्थ्यात् तत्र तावत् परेण नकारेण न तु पूर्वणकारेण इति तत्र सिद्धान्तः कृतः। अन्प्रत्याहारस्थले तत्र निर्णयः कृतः। इदानीम् इन् ग्रहणेषु संशयः नाम इन् प्रत्याहार घटितानि यानि वर्तन्ते तत्र इन् प्रत्याहारः पूर्वेण वा परेण वा इति संशयः। इत्युक्तौ तत्र इवोः तत्र कुत्र अचिश्नुधातु ब्रुवाम् इवोरियङ् वङ्गौ इति सूत्रम्। इवोः इति निर्देशः कृतः तस्मिन् सूत्रे। इवोः इति निर्देश सामर्थ्यात् इन् इति सर्वत्र परनकारेणैव न तु पूर्वनकारेण इति इन् प्रत्याहारः सर्वत्र परनकारेण इति सिद्धान्तः कृतः। तदुत्तरं द्विवारम् अनुबन्धकरणं किमर्थम्, अन्यः वर्णः संयोजयितुं शक्यते वा इति विचारः कृतः। अन्ते व्याख्यानतो विशेष प्रतिपत्तिः इति परिभाषां व्याख्याय व्याख्यानात् संशय निवृत्तिः भवति इति निश्चयः कृतः। माहेश्वर सूत्राणि 14 वर्तन्ते। तत्र अन्तिमाः वर्णाः ये वर्तन्ते, अंत्यवर्णाः ये वर्तन्ते ते सर्वेपि अनुबन्धाः परमेश्वरेण कृताः इति। अन्ये वर्णाः परमेश्वर अनुग्रहात् प्राप्ताः। अतः अन्यवर्णानाम् अनादित्वम् अंत्यवर्णानां सादित्वम् इति तत्तद् व्याख्यानेषु व्याख्यातृभिः विवेचितं वर्तते। अनुबन्धाः सर्वेपि एकं णकारं विहाय एकवारमेव तत्तत् सूत्रेषु अनुबन्धत्वेन संयोजिताः। परन्तु णकारस्तावत् ऐवन् सूत्रेऽपि वर्तते, एवमेव अळन् सूत्रेऽपि वर्तते। तत्र संशयः भवति, किं भाष्ये किमुक्तम्, अन्ग्रहणेषु इन्ग्रहणेषु च सन्देहो भवति पूर्वेण वा स्युः परेण वा इति। अन्ग्रहणेषु इन्ग्रहणेषु च नाम अन्ग्रहणेषु अन्गृह्यते यस्मिन् तत् अन्ग्रहणं। तत्र अन्प्रत्याहार पूर्वेण णकारेण प्रत्याहारः कर्तव्यो वा परेण णकारेण वा इति संशयः। एवं इन् घटितानि यानि सूत्राणि वर्तन्ते तत्रापि पूर्वणकारेण प्रत्याहारः उत परणकारेण इति संशयः। कुतः अयं संशयः आगतः? यतः णकारः द्विवारं सूत्रद्वये अनुबन्धत्वेन संयोजितः, अतएव पूर्वणकारेण अयं प्रत्याहारः परणकारेण वा इति तत्तत् सूत्रेषु संशयः जायते। यदि संशयः वर्तते तर्हि संशयजनकं तत्तल्लक्षणम् अप्रामाणिकं भवति, तत्तच्छास्त्रम् अप्रामाणिकं भवति। यदि अप्रामाणिकं तस्मिन् शास्त्रे प्रवृत्तिः न स्यात्। अयं दोषः कुत्र
अयं दोषः अनघटित सूत्राणि कानि इन घटित सूत्राणि कानि इति संशयः जायते। ढलोपे पूर्वस्य दीर्घोणः इति सूत्रम्। ढलोपे पूर्वस्य अणः दीर्घः। ढलोपे नाम ढलोपनिमित्ते ढकारे परे रेफलोपनिमित्ते रेफे परे नाम ढोढे लोपः। रोरि ढकारलोपस्य निमित्तं ढकारः, रेफलोपस्य निमित्तं रेफः। तस्मिन् परे नाम ढलोपनिमित्ते ढकारे परे रेफलोपनिमित्ते रेफे वा परे पूर्वस्य अणः दीर्घः विधीयते। किमुदाहरणं? पुनारमते शम्भूराजते। अस्मिन् सूत्रे अन् इति शब्दः वर्तते। तत्र संशयः जायते। किमिति? अत्र अण् ऐवन् सूत्रस्थ नकारेण प्रत्याहारः वा अथवा लन् सूत्रस्थ नकारेण वा इति संशयः जायते। तदानीं सिद्धान्ती समादधाति असन्दिग्धं पूर्वेण इति। असन्दिग्धं नाम सन्देहरहितं पूर्वेणैव न तु परेण इति। अत्र सन्देहः नास्ति, पूर्वनकारेणैव प्रत्याहारः। तदानीं कश्चन पृच्छति इति पूर्वेण इत्युक्तौ तत्र काचित् युक्तिः प्रदर्शनीया। अतः कश्चन पृच्छति किं कारणं? पूर्वनकारेणैव इत्युक्तौ कश्चन एकदेशी समादधाति। किमिति? पराभावात् परेणः न सन्ति नाम ढलोपनिमित्ते ढकारे परे रेफलोपनिमित्ते रेफे वा परे परेणः न सन्ति नाम लन् सूत्रस्थनकारेण यत्र प्रत्याहारः क्रियते यदि प्रत्याहारः क्रियते तर्हि अन् नाम ऐवु इति वर्णान् विहाय तदनन्तर वर्णाः कुत्रापि नोपलभ्यन्ते पराभावात् इति केन उक्तं? केनचित् एकदेशिना उक्तम्। इदम् एकदेशिनः समाधानं न तु सिद्धान्तिनः। एकदेशिना किमुक्तं? परे अणः न सन्ति इति। अतः अत्र संशयः नास्ति। यदि अयवु अनन्तरवर्णाः तत्र नोपलभ्यन्ते ढलोपे पूर्वस्य दीर्घोणः इत्यत्र पूर्वनकारेणैव प्रत्ययः प्रत्याहारः इति निश्चयः जायते। संशय एव नास्ति इति एकदेशिना उक्तं पराभावात् इति। तदानीं कश्चन तटस्थः तत्र शङ्कते। किमिति? आतृढः नाम एकदेशिना यत् समाधानमुक्तं तत् निराकरोति कश्चन तटस्थः। पराभावादित्युच्यते तत्र वर्तन्ते कुत्र? आतृढः आवृढः तत्र ऋकारः उपलभ्यते। परेणः न सन्ति पराभावात् इति कथं वक्तुं शक्यते इति। कथम्? आतृढः आवृढः आङ् पूर्वात् तृः धातुः अथवा वृः धातुः ततः क्तप्रत्ययः आङ् पूर्वात् तृः धातोः क्तप्रत्ययः आ तृः त। एवं स्थिते होढः हकारस्य ढत्वम् आतृढ त। झषस्तथोर्धोधः अनेन सूत्रेण तकारस्य धकारः आतृढ ध। ष्टुनाष्टुः ष्टुत्वं किल? धकारस्य ष्टुत्वेन कः भवति? ढकारः भवति। आतृढ ढ। एवं स्थिते
ढो ढे लोपः ढकारस्य ढकारे परे लोपः विधीयते एवं अनेन सूत्रेण ढकारस्य लोपे आतृ ढ इदानीं ढलोपनिमित्त ढकारः वर्तते आतृ ऋकारः वर्तते अयं ऋकारः अन् प्रत्याहार घटकः परः भवति आयवन् ऋलिक् परः भवति अतः परः वर्तते परस्य उपलम्भात् पराभावात् इति युक्तिः कथं संगच्छते न संगच्छते इति तटस्थेन एकदेशिनः मतं निराकृतम् तदानीं सिद्धान्ती समादधाति पूर्वेण नकारेण इव प्रत्याहारः कुत्र ढलोपे पूर्वस्य दीर्घोणः कथं ढलोपे पूर्वस्य दीर्घोणः इति अस्ति अन्ग्रहण सामर्थ्यात् दीर्घः कस्य भवति अचः भवति अतः ऐवन् ऋलिक् एवं ऐ औच् चकारेणैव प्रत्याहारः भवति ढलोपे पूर्वस्य दीर्घोचः तावन्मात्रमेव भवतु लन् पर्यन्त गमनं किमर्थम् ढलोपे पूर्वस्य दीर्घोचः इति अकृत्वा ढलोपे पूर्वस्य दीर्घोणः इति अन्ग्रहणं कृतम् अन्ग्रहण सामर्थ्यात् अत्र अण् पूर्वणकारेणैव न तु परणकारेण अथवा अन्ग्रहणमेव मास्तु ढलोपे पूर्वस्य दीर्घः इति समाधानान्तरं ढलोपे पूर्वस्य दीर्घः इति सूत्रं दीर्घः कस्य भवति इति संशयः परन्तु अचश्च इति परिभाषा वर्तते ह्रस्वदीर्घप्लुतशब्दाभ्यां यत्र अज् विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते एवञ्च अत्र अचश्च इति परिभाषया प्रकृतसूत्रे अचः इति पदम् उपतिष्ठते एवञ्च परिभाषयैव अज्ग्रहणलाभात् ढलोपे पूर्वस्य दीर्घः तावन्मात्रमेव भवतु अन्ग्रहणमेव मास्तु अतः संशयस्य अत्र अवकाश एव नास्ति इति सिद्धान्तिना समाहितम् ततः अन्यत्र संशयः कुत्र केणः तस्य को वार्थः कप्रत्यये परे अणः ह्रस्वः भवति इति कप्रत्यये परे अणः अत्रापि अण् पदं वर्तते अण् प्रत्याहारः अत्रापि गृहीतः अत्रापि संशयः आगतः पूर्वणकारेण वा परणकारेण वा इति सिद्धान्तिना किमुक्तं पूर्वेण न तु परेण असन्दिग्धं सन्देह एव नास्ति इति तदानीं किं कारणम् इत्युक्तौ कश्चन एकदेशी पूर्ववत् समादधाति के परेणः सन्ति परेणः न सन्ति के परे नाम कप्रत्यये परे ऐवन् ऋकारादारभ्य ये अनन्तरवर्णाः वर्तन्ते ते न सन्ति अतः अत्र संशयः नास्ति पूर्वणकारेणैव प्रत्याहारः न तु परणकारेण इति एवं स्थिते कश्चित् तटस्थः पुनः शङ्कां करोति नाम एकदेशिनः समाधानं निराकरोति गोका नौका इति शब्दद्वयं गो शब्दात् कप्रत्ययः एवमेव नौ शब्दात् कप्रत्ययः गोका नौका गोका इत्यत्र ओकारः अस्ति नौका इत्यत्र औकारः अस्ति अतः पराभावात् इति कथं वक्तुं शक्यते अतः एकदेशिनः यत् समाधानं वर्तते तत् समाधानं नोचितम् इति तदानीं सिद्धान्ती वदति केणः अन्ग्रहण सामर्थ्यात्
अत्र अनेन सूत्रेण किं विधीयते? ह्रस्वः। ह्रस्वः कस्य भवति? अचः भवति। अतः केचः इत्येव वक्तुं शक्यते, केणः इत्युक्तम्। अतः अचः इत्यनुक्त्वा अन्ग्रहण सामर्थ्यात् पूर्वेण नकारेण प्रत्याहारः। अथवा अन्ग्रहणं मास्तु, के ह्रस्वः भवति, तर्हि ह्रस्वः इत्युक्तौ ह्रस्वग्रहणेन ह्रस्वशब्देन यत्र ह्रस्वः विधीयते तत्र अचश्च इति परिभाषया अचः इति पदम् उपतिष्ठते। तर्हि तया परिभाषयैव अचः इत्यर्थलाभे तत्र अणः ग्रहणमपि नावश्यकम्, अच्ग्रहणस्यापि आवश्यकता नास्ति। एवञ्च केणः इति सूत्रे संशयस्य अवकाशः नास्ति, केणः इति तत्र पूर्वणकारेणैव प्रत्याहारः इति निर्णयः कृतः। अन्यत्र पुनः संशयः, अणो प्रगृह्यस्यानुनासिकः, अप्रगृह्यस्य अणः अनुनासिकः विधीयते। कुत्र? दधि मधु इति अवसाने विद्यमानस्य, अवसाने अप्रगृह्यस्य अवसाने विद्यमानस्य अणः अनुनासिकः विकल्पेन भवति। दधि दधि, मधु मधु इति। उदाहरणम्, अत्रापि संशयः, अन्प्रत्याहारः पूर्वणकारेण वा परणकारेण वा इति। तर्हि सिद्धान्तिना उक्तम् असन्दिग्धं पूर्वेण न तु परेण। अत्रापि संशयः नास्ति, पूर्वणकारेणैव प्रत्याहारः इत्युक्तौ तत्र कश्चन किं कारणम् इति प्रश्नं कृतवान्। कारणं किम् इति। तदानीम् एकदेशी वदति अणो प्रगृह्यस्यानुनासिकः इति किल। तत्र ऋकार ऐवु अनन्तरवर्तिनः ये वर्णाः ते अवसाने ते न सन्ति इति। अतः अत्र पराभावात् पूर्वेण नकारेणैव प्रत्याहारः न तु परेण इत्युक्तं केन उक्तम्? एकदेशिना उक्तम्। तदानीं तटस्थः तन्मतं निराकरोति। किमिति? तेन किमुक्तं? न हि पदान्ताः परेण सन्ति इति किल एकदेशिना उक्तं। पदान्ताः परेणः न सन्ति इति। तर्हि तटस्थः तन्निराकरोति। कर्तृ हर्तृ, अत्रापि किमस्ति? अवसाने ऋकारः वर्तते। नाम पराभावात् इति कथनं कथं संगच्छते? न हि पदान्ताः परेण सन्ति इति एकदेशिनः यत् समाधानं वर्तते तत् समाधानम् असङ्गतम् इति। इदानीं संशयः आगतः, पूर्वेण परेण वा? सिद्धान्तिना किमुक्तम्? असन्दिग्धम् इत्युक्तं। तर्हि कथम् असन्दिग्धम् इत्युक्तौ सिद्धान्ती समादधाति पूर्ववदेव अणो प्रगृह्यस्यानुनासिकः इति किल। अत्रापि अनुनासिकः कस्य भवति? अचः भवति। अतः अन्ग्रहणं मास्तु, अच्ग्रहणमेव भवतु। अचो प्रगृह्यस्यानुनासिकः, परन्तु अन्ग्रहणं कृतम्। अन्ग्रहण सामर्थ्यात् अत्र पूर्वेण नकारेणैव अत्र सूत्रे प्रत्याहारः। कुत्र? अणो प्रगृह्यस्य इति सूत्रे, न तु परनकारेण इति। अथवा पूर्ववत् समाधानम् अचः इति उपतिष्ठते, अतः अच एव तत्र प्रगृह्यं प्रवर्तते। प्रगृह्यं कस्य? अचः इति। एवञ्च अत्रापि संशयः नास्ति इति।
पुनः संशयः जायते कुत्र उरन् रपरः इति सूत्रे अन्ग्रहणं वर्तते तत्र संशयः जायते ऋकारस्थाने यः अण् सः रपरः सन्नेव प्रवर्तते इति अत्रापि संशयः भवति पूर्वणकारेण प्रत्याहारः उत परणकारेण इति तर्हि तत्रापि उक्तं सिद्धान्तिना असन्दिग्धं पूर्वेण न तु परेण इति तर्हि किं कारणम् इति कारणे पृष्टे कश्चन एकदेशी समादधाति ऋकारस्थानिकः परान् नास्ति नाम ऋकारस्थानिकः यदि लन्सूत्रस्थणकारेण प्रत्याहारः तर्हि अयुः अनन्तर वर्णः ऋकारस्थानिकः नोपलभ्यते इति अतः संशयः नास्ति कथं नास्ति पूर्वणकारेणैव प्रत्याहारः न तु परणकारेण इति अत्रापि हेतुः पराभावात् इति पराभावात् ऋकारमारभ्य ये वर्णाः वर्तन्ते तद्घटकः ऋकारस्थानिकः अण् नास्ति इति तदानीं तटस्थः तन्मतम् एकदेशी मतं निराकरोति तादृशः वर्णः उपलभ्यते इति कुत्र एकम् उदाहरणं कर्तृर्थं कर्तृ अर्थ एवं वर्तते इदानीम् इको यणचि यणादेशः क्रियते एकस्थाने यन् स्यात् ऋकारः अच् अच् परत्वेन वर्तते तस्य अत्र कः भवति ऋकारस्य स्थाने रेफः भवति नाम ऋकारस्य स्थाने रेफः कर्तृर्ध रेफः वर्तते ऋकारस्थानिकः अयम् अयं रेफः परान् भवति नाम ऋका अयुः अनन्तर वर्णेषु अयं रेफः वर्तते नाम परणकारेण यदि प्रत्याहारः नाम परान् भवति पराभावात् इति युक्तिः कथं संगच्छते इति प्रश्नः आगतः इदानीं सिद्धान्ते प्रश्नमुखेन समादधाति सिद्धान्ते प्रश्नमुखेन नाम ऋकारस्थानिकस्य पराणः ऋकारस्थानिकः अत्र कः रेफः तस्य कः प्रवर्तते उरन् रपरः इति सूत्रेण रपरत्वं नाम पुनः रेफः भवति ऋकारस्थानिकस्य रेफस्य अन्त्वेन उरन् रपरः इति सूत्रेण पुनः रेफः प्रवर्तते किञ्च स्यात् तेन का वा हानिः इति प्रश्नः तर्हि एकदेशी इदानीं शङ्कते इतः परम् एकदेशी तटस्थयोः मध्ये कोलाहलः प्रचलति सिद्धान्तिना ऋकारस्थानिकरेफस्य पुनः रपरत्वं भवतु नाम रेफः भवतु रेफद्वयं तर्हि का वा हानिः इत्युक्तौ एकदेशी शङ्कते कर्तृर्थम् इत्यत्र रेफयोः द्वयोः श्रवणं प्रसज्येत इति रेफयोः द्वयोः श्रवणं प्रसज्येत इति तदानीं कश्चन तटस्थः समादधाति रेफयोः द्वयोः श्रवणं न भवति कुतः न भवति इत्युक्तौ हलो यमां यमि लोपः हलो यमां यमि लोपः इति सूत्रमस्ति तेन सूत्रेण एकस्य रेफस्य लोपः भवति यदि लोपः
तर्हि रेफद्वय श्रवण आपत्तिः नास्ति इति। तदानीम् एकदेशी पुनः शङ्कते हलोयमां यमिलोपः इति लोपः वैकल्पिकः। अतः लोपाभावपक्षे रेफद्वय श्रवण प्रसंगः किल इति। तदानीं पुनः तटस्थः समादधाति हलोयमां यमि लोपः इति मास्तु। तर्हि केन सूत्रेण लोपः? रोरि रेफस्य रेफे परे नित्यं लोपः। तर्हि अत्र कर्तृर्थं रेफस्य रपरत्वेपि एकस्य रेफस्य लोपः भवति, रेफद्वय श्रवण प्रसंगः नास्ति इति तटस्थेन समाधानम् उक्तम्। तदानीम् एकदेशी पुनः शङ्कते रोरि इत्यत्र पदान्तस्य इति अनुवर्तते। नाम कस्य रेफस्य लोपः भवति? पदान्तस्य रेफस्य लोपः भवति। प्रकृते कर्तृर्थम् इत्यादौ पदान्तत्वं नास्ति। यत्र यत्र ऋकारस्थानिकः रेफः तत्र सर्वत्रापि यदिरपरत्वं तदानीं रेफद्वय श्रवणं प्रसज्येत। तत्र पदान्तत्वाभावेन रेफस्य रोरीति लोपस्य प्रसक्तिः न भवेत्। यदि पदान्तस्य इत्यस्य अनुवृत्तिः न स्यात्, मास्तु अनुवृत्तिः इति एकदेशी वदति। तदानीं तटस्थः दोषं दर्शयति। यदि पदान्तस्य इत्यस्य अनुवृत्तिः न स्यात् तर्हि अव्याप्तिः दोषः। अव्याप्तिः इत्युक्तं किल? कुत्र अव्याप्तिः? अव्याप्तिः नाम यत्र लक्षणस्य प्रसक्तिः अपेक्ष्यते तत्र यदि लक्षणस्य प्रसंगः न भवति तर्हि अव्याप्तिः। कुत्र इत्युक्तौ उदाहरणद्वयं प्रदर्शितम्। अजर्घाः अपास्पाः। तत्र भाष्ये किमुक्तम्? येह हि लोपो न स्यात् जगृधेः लङ् अजर्घाः पास्पर्धेः अपास्पाः इति। इह लोपो न स्यात् अजर्घाः अपास्पाः। कथम् अजर्घाः? अत्र प्रक्रिया काचित् वर्तते, पश्यन्तु। यङ्लुगन्तं रूपं गृध अभिकाङ्क्षायां गृध धातुः दैवादिकः, तस्मात् यङ् प्रत्ययः केन सूत्रेण? धातोरेकाचो हलादेः क्रिया समभिहारे यङ् तस्य लुक् यङोचि च तस्य लुक् द्वित्वादिकं कृतं, संयङोः द्वित्वादिकं कृतं। जगृध एवं वर्तते। गृधेः यङ्लुकि जगृध। ततः लङ् लङि कथं वर्तते? मध्यम पुरुष एकवचने मध्यम पुरुषैकवचने सिप् प्रत्ययः अजगृध स एवं वर्तते। अस्याम् अवस्थायां स्मर्यते सूत्रं ऋग्रिकौ च लुकि। ऋग्रिकौ च लुकि यङ्लुक् प्रकरणे वर्तते। अनेन सूत्रेण ऋगागमः। यदि ऋगागमः तर्हि जर्गृध्। जगृध् इत्यत्र ऋगागमः कृतः, तर्हि जर्गृध्। इदानीं पुगन्तलघूपधस्य च गुणः क्रियते, लघूपधगुणः क्रियते। तर्हि कथं वर्तते? अजर्गर्ध जस्त्वम् अजर्गर्ध अज आनम अरागमः अजर्गर्धस्। ततः
सकारस्य हल्ङ्याभ्यो दीर्घात् सुतिस्य वृत्तं हलि तत्र सकारस्य लोपः अजर्गर्द् दकारस्य ऋत्वं केन सूत्रेण दश्च दश्च इति सूत्रेण दकारस्य ऋत्वे अजर्गर् ऋ इदानीम् अजर्गर् पदं न भवति यदि पदं न भवति रोरि इति सूत्रेण रेफस्य लोपः न स्यात् अतः पराभावात् रेफद्वयश्रवणं प्रसज्येत इति दोषः अवशिष्टः पराभावात् इति हेतुः न युक्तः तर्हि अजर्गाः इति रूपं कथम् अजर्गर् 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 एकाचो भशो भश् झषन्तस्य स्थ्वोः अजर्घर् भश् भावेन गकारस्य घकारघत्वम् रोरि रेफलोपः ढलोपे पूर्वस्य दीर्घोणः अजर्घाः एवं रूपम् ततः अपास्पाः पास्पर्धेः किं रूपम् अपास्पाः नाम स्पर्ध धातोः यङ्लुकि अपास्पाः एवं रूपं भवति पश्यन्तु एवं यङ्लुकि अजर्घाः तत्रापि अपास्पाः अपास्पाः इति कथम् अपास्पर्धसु नाम तत्रापि यङ्लुक् पास्पर्ध अरागमः मध्यमपुरुषैकवचनं सिप्रत्ययः अपास्पर्ध स जस्त्वं धकारस्य जस्त्वं दश्च ऋत्वं सकारस्य लोपः अपास्पर् अत्र रोरि रेफलोपः पदान्तस्य इति नास्ति इति सिद्धान्तितं किल अपास्पर् रोरि इति रेफलोपः ततः ढलोपे पूर्वस्य दीर्घोणः दीर्घे अपास्पाः इति रूपम् एवञ्च रोरि इत्यत्र पदान्तस्य अनुवृत्तिः नास्ति तर्हि कर्तृर्थम् इत्यादौ रोरि इति सूत्रेण नित्यं लोपः प्रवर्तते रेफद्वयश्रवणापत्तिः नास्ति एवञ्च पराभावात् इति हेतुः युज्यते किल इति तत्र समाधानम् उक्तम् पुनः शङ्कते मातॄणां पितॄणां मातृ आम् षष्ठी बहुवचनम् नुडागमः मातॄणां नामि इति सूत्रेण ऋकारस्य स्थाने दीर्घः क्रियते अत्र ऋकारस्थानिकः अस्ति मातॄणाम् एवं स्थिते ऋकारस्थानिकस्य ऋकारस्य अन्त्वात् तत्र उरन् रपरः इति सूत्रेण रपरत्व प्रसङ्गः एवञ्च पराभावात् इति कथं वक्तुं शक्यते कुतः ऋकारस्थानिकः वर्तते वर्णः कः वर्तते मातॄणाम् इत्यत्र मातॄणाम् इत्यवस्थायां दीर्घः ऋकारस्य स्थाने दीर्घः ऋकारः नाम ऋकारस्थानिकः परः वर्तते तस्य रपरत्वं प्राप्नोति पराभावात् इति हेतुः अयुक्तः इति तस्य समाधानम् उच्यते आचार्य प्रवृत्तिः ज्ञापयति नात्र रपरत्वं भवति यदयं रोतयिद्धातोः इति धातुग्रहणं करोति इति भाष्ये समाधानम् उक्तम् आचार्य प्रवृत्तिः ज्ञापयति नात्र रपरत्वं भवति कुत्र मातॄणाम् इत्यादौ रपरत्वं न भवति आचार्य प्रवृत्तिः ज्ञापयति यदयं रोतयिद्धातोः इति धातुग्रहणं करोति रोतयिद्धातोः अनेन सूत्रेण किं विधीयते ऋकारस्य यत्वं विधीयते ऋकारस्य यत्वं विधीयते तत्र धातुग्रहणं कृतं
किमर्थं कृतं धातुग्रहणं यदि धातुग्रहणं न स्यात् तर्हि मातॄणां तत्रापि ऋकारः वर्तते तर्हि रोतयित् धातोः इति नास्ति रोतयित् अत्रापि यत्वं प्रसज्येत तद्वारणाय अत्र किं कृतं धातुग्रहणं कृतम् इदानीं प्रश्नः उदेते भवता किमुक्तम् उरन् रपरः इति रपरत्वं विधीयते ऋकारस्थानिकस्य अणः रपरत्वं मातॄणां मातृ ऋकारस्य नामीति सूत्रेण दीर्घः ऋकारस्थानिकः अण् इत्युक्तौ ऋकारः तस्य रपरत्वं भवदुक्तरीत्या कृतं तर्हि कथं वर्तते ऋर् इति तर्हि अत्र ऋकारान्तस्य इदानीं किम् अत्र भवति रोतयित् ऋर् इति किल जातं तर्हि ऋकारः अंचे न वर्तते ऋकारस्य अंचत्वं नास्ति यदि ऋकारस्य अंचत्वं नास्ति ऋर् इति किल रेफान्तत्वं वर्तते ऋतयित् इति सूत्रस्य प्रवृत्तिरेव नास्ति तद्वारणाय कृतं धातुग्रहणं व्यर्थं स्यात् व्यर्थं सत् किं ज्ञापयति मातॄणाम् इत्यादौ यः ऋकारस्थानिकः यः अण् तस्य रपरत्वं न भवति इति एवञ्च धातुग्रहणं मातॄणाम् इत्यादौ यत्ववारणाय स्वांशे चरितार्थं वर्तते अनेन किं लब्धं पराभावात् इति हेतुः युज्यते किल पुनः शंका क्रियते धातुग्रहणं यर्थं सत् ज्ञापयति इत्युक्तं मातॄणाम् इत्यत्र कथं वारितम् अंचत्वाभावात् रपरत्वे कृते ऋकारस्य अंचत्वाभावात् इति तर्हि इह तर्हि न प्राप्नोति चिकीर्षति जिहीर्षति इति शंका कृता चिकीर्षति कथं कर्तुमिच्छति क्रै धातोः सन् प्रत्ययः इच्छार्थे सन् प्रत्ययः सन् प्रत्यये कृ स धातोः द्वित्वं कृतं कृ कृ उरत् रपरत्वं हलादिशेषः अनन्तरं कुहोश्चुः यत्वं चिकृ स एवं स्थिते अज्जनगमांसनि अनेन सूत्रेण ऋकारस्य दीर्घः कृतः ऋकारस्य दीर्घे उरन् रपरः इति सूत्रेण यदि रपरत्वं प्राप्नोति तर्हि ऋकारस्य अंचत्वं नास्ति यदि अंचत्वं नास्ति तर्हि ऋतयिद्धातोः अनेन सूत्रेण यत्वं न प्राप्नोति अत्र दोषः वर्तते अतः पराभावादिति हेतुः न युज्यते इति नाम मातॄणाम् इत्यत्र कथमुक्तं या युक्तिः प्रदर्शिता नाम अंचत्वाभावात् तत्र ऋतयिद्धातोः न प्रवर्तते अतः धातुग्रहणं यर्थं सत् ज्ञापयति इति तुल्ययुक्त्या चिकीर्षति जिहीर्षति अत्रापि किं न प्राप्नोति अंचत्वाभावात् ऋतयिद्धातोः इति यत्वं न प्राप्नोति इति तर्हि कश्चन आक्षेपस्य परिहारं प्रदर्शयति भवतु रपरत्वं रपरत्वे ऋकारस्य अंचत्वं नास्ति ऋतयिद्धातोः तस्य प्रवृत्तिः मास्तु उपधायाश्च उपधायाः ऋकारस्य यत्वं प्रवर्तते तर्हि तुल्ययुक्त्या मातॄणाम्
इत्यत्रापि उपधायाश्च यत्वं प्रवर्तते किल। यथा चिकीर्षति इत्यत्र दोषवारणाय उपधायाश्च यत्वं प्रवर्तते इति समाधानमुक्तं, तुल्ययुक्त्या मातॄणाम् अत्रापि यत्वं प्रवर्तते। तस्य वारणाय किं वक्तव्यम्? उपधायाश्च इति सूत्रे धातोः इत्यस्य अनुवृत्तिः अपेक्ष्यते। एवञ्च धातुग्रहणस्य चारितार्थ्येन कथं तस्य ज्ञापकत्वं नास्ति। अतः उरन्रपरः इत्यत्र अन्ग्रहणं पूर्वेण न तु परेण इति वक्तुं नैव शक्यते किल, संशयः वर्तते इत्युक्तौ तत्र सिद्धान्ती वदति उरन्रपरः अन्ग्रहण सामर्थ्यात् तत्र अन् प्रत्याहारः पूर्वणकारेणैव न तु परणकारेण, नो चेत् उरज्रपरः इत्येव वदेत् इति। पुनः अन्यत्र दोषः अनुदित्सवर्णस्य च प्रत्ययः इति। अविधीयमानः अन् उदिच्य सवर्णस्य ग्राहकः भवति। अत्रापि अन् पूर्वणकारेण वा परणकारेण वा इति। तत्र संशयस्य निवृत्तिः क्रियते। उर्ऋत् इति सूत्रमस्ति। ऊहु ऋत्, ऊहु ऋकारस्य स्थाने ऋत् ऋकारः क्रियते। ऋत् इति तपरकरणस्य प्रयोजनं तत्कालिक एव स्यात्। नाम ऋकारस्य, ऋकारः इत्युक्तौ तत्र ग्राहकसूत्रं प्रवर्तते। ऋकारस्य ऋकारस्य च ऋत् ऋकार एव भवति इति। तत् सूत्रस्थं तपरकरणं ज्ञापकं भवति। कथम्? अत्रत्य अन्ग्रहणं परणकारेणैव न तु पूर्वणकारेण इति। उर्ऋत् इति सूत्रेण ऋकारस्य ऋकारः विधीयते। कृत संशब्दने इति धातुः, तस्य लुङि कृत् इति किल। ऋकारस्य अनेन सूत्रेण ऋत्वे अचीकृतत् इति रूपम्। ऋत्वाभावपक्षे अचिकीर्तत् इति रूपम्। रूपद्वयं पश्यन्तु। अत्र रूपद्वयस्य प्रसक्तिः नास्ति। उर्ऋत् इति तपरकरणं किमर्थं कृतं? ऋकारस्य स्थाने दीर्घवारणाय। यदि ऋः इत्युच्यते तर्हि ग्राहकसूत्रस्य प्रवृत्तिः स्यात्। नाम उर्ऋत् इत्यत्र तपरकरणं न स्यात्, तर्हि दीर्घस्यापि प्रसक्तिः स्यात् इति धिया तपरकरणं कृतम्। अनुदित् सवर्णस्य च प्रत्ययः इति सूत्रे यदि अन्ग्रहणं पूर्वणकारेण स्यात् तर्हि पूर्वणकारेण अयुवुन्, तर्हि ऋकारः अन् प्रत्याहार घटकः न भवति। तर्हि अनुदित् सवर्णस्य च प्रत्ययः इति सूत्रस्य प्रसक्तिः नास्ति। सवर्णग्राहकत्वाभावेन ऋकारस्य प्रसक्तेरभावात् तपरकरणं व्यर्थं स्यात्। तपरकरणं व्यर्थं सत् किं ज्ञापयति? अनुदित् सूत्रे अन् परणकारेण न तु पूर्वणकारेण इति। तदेव उक्तं भाष्ये। अस्मिन् स्तरिः अन्ग्रहणे सन्देहः अनुदित् सवर्णस्य च प्रत्ययः इति। तस्य समाधानं किमुक्तं? उर्ऋत् इति तपरकरणेन परणकारेण प्रत्याहारः न तु पूर्वणकारेण इति। अन्ग्रहणेषु समाप्तम्। इदानीम् इन्ग्रहणेषु तर्हि सन्देहः इति। इन् घटितानि यानि सूत्राणि वर्तन्ते तत्र इन् पूर्वणकारेण प्रत्याहारः उत परणकारेण इति। तत्रापि भाष्ये उक्तम् असन्दिग्धं परेण न पूर्वेण
इति। अत्रापि संशयः नास्ति, असन्दिग्धं परनकारेणैव प्रत्याहारः न तु पूर्वनकारेण इति। अत्र कारणं किं, का वा युक्तिः इत्युक्तौ भाष्ये उच्यते यत्र इच्छति पूर्वेण संवृज्य ग्रहणं। किमुक्तं, यत्र इच्छति पूर्वेण संवृज्य ग्रहणं तत्र करोति, संवृज्य ग्रहणं तत्र करोति इवोरिति तच्च गुरु भवति। यत्र पूर्वेण ग्रहणम् इष्टम् अचिश्नुधा धातुभ्रुवाम् इवोरियं वङ्गौ, अत्र पूर्वणकारेण ग्रहणमिष्टं परन्तु संवृज्य ग्रहणं करोति। अर्थात् ये वु इन् इति प्रत्याहारम् अकृत्वा किं क्रियते, इश्च वुश्च यू संवृज्य इकारस्य इको यणचि इति सूत्रेण यणादेशं कृत्वा युवोः इति प्रयुज्यते। इणः इति तत्र न प्रयुज्यते। इणः युवोः अनयोः को वा भेदः इत्युक्तौ तत्र प्रदर्श्यते मात्रा भेदः वर्तते। कथं मात्रा भेदः, युवोः इत्युक्तौ सार्धतिस्रः मात्राः। युवोः यकार वकार, यकारः अर्धमात्रा, वकारः अर्धमात्रा, वो मात्राद्वयं नाम तिस्रः मात्राः। इदानीं विसर्गः वर्तते किल, विसर्गस्य अर्धमात्रा। युवोः इत्युक्तौ सार्धतिस्रः मात्राः। प्रत्याहारग्रहणे पुनः तिस्रः मात्राः इति। इणः इत्युक्तौ इकारस्य एका मात्रा, अणकारस्य व्यञ्जनस्य अर्धमात्रा, तदुत्तरवर्तिनः अकारस्य एका मात्रा, विसर्गस्य पुनः अर्धमात्रा, आहत्य तिस्रः मात्राः। युवोः इत्युक्तौ सार्धतिस्रः मात्राः, इणः इत्युक्तौ तिस्रः मात्राः। एवञ्च मात्रालाघवं वर्तते। अर्धमात्रालाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति। एवञ्च मात्रालाघवात् इणः इति वक्तव्ये युवोः इति गुरुन्यासं करोति, गुरुनिर्देशं करोति। तेन ज्ञाप्यते इन्ग्रहणेषु परेण णकारेण प्रत्याहारः न तु पूर्वणकारेण इति। एवञ्च इन्ग्रहणेष्वपि सन्देहः नास्ति। अत्र प्रश्नः क्रियते, नकारद्वयम् एक एव नकारः ऐवन् सूत्रे एवं लन् सूत्रे च किमर्थम् अन्यः वर्णः अनुबन्धत्वेन संयोजयितुं शक्यते किल इति। तेन ज्ञाप्यते, नाम तत्र भाष्ये वर्तते वर्णोत्सत्ताविव अयं नकारः द्विः अनुबध्यते। किं पुनः वर्णोत्सत्ताविव अयं नकारः द्विः अनुबध्यते, परन्तु अत्र तादृशी स्थितिः नास्ति। अन्ये वर्णाः सन्ति, यदि अन्ये वर्णाः सन्ति तान् विहाय अयमेव नकारः वारं वारं ऐवन् सूत्रे एवं लन् सूत्रे च अनुबन्धत्वेन कुतः संयोज्यते इति प्रश्नः। प्रश्ने तस्य समाधानम् उच्यते, एतद् ज्ञापयत्याचार्यः भवत्येषा परिभाषा व्याख्यानतो विशेष प्रतिपत्तिः न हि सन्देहादलक्षणम् इति। एतद् ज्ञापयति लन् सूत्रे एवं ऐवन् सूत्रे उभयत्रापि णकार एव द्विवारम् अनुबन्धत्वेन संयोजितः। तेन किं ज्ञाप्यते इत्युक्तौ व्याख्यानतः विशेष प्रतिपत्तिः न हि सन्देहात् अलक्षणम्। अलक्षणं
लक्षणं नाम शास्त्रम् अननुष्ठापकं लक्षणम् अलक्षणं यत्र संशयः भवति तत्र अप्रामाण्य ज्ञानं जायते इदं लक्षणम् अप्रमाणम् इति यदि अप्रामाण्य ज्ञानं जायते तर्हि तत्र प्रवृत्तिः न भवति अतः संशयस्य निवृत्तिः कर्तव्या संशयस्य निवृत्तिः कथं भवति व्याख्यानात् भाष्यकाराणां व्याख्यानात् विशेष प्रतिपत्तिः प्रतिपत्तिः नाम ज्ञानं विशेष ज्ञानं व्याख्यानात् भवति संदेहात् इदम् अलक्षणम् इति न यत्र संशयः वर्तते तत्र संशय निवृत्तिः व्याख्यानात् भवति नो चेत् इदं शास्त्रम् इदं लक्षणम् अप्रमाणम् इति ज्ञानं स्यात् अतः भाष्यकारादीनाम् अथवा भाष्यकाराणां व्याख्यानवशात् संशय निवृत्त्या अप्रामाण्य ज्ञानम् अस्माकं कुत्रापि न भवति तथा च ज्ञापकादि क्लेशस्य आवश्यकता नास्ति यत्र अन्ग्रहणम् अथवा इन्ग्रहणं तत्र पूर्वेण वा परेण वा इति संशयः तर्हि संशयस्य निवृत्तिः व्याख्यानात् भवति ज्ञापकाद्याश्रयेण प्रयुक्त क्लेशस्य आवश्यकता नास्ति इति सिद्धान्तः।